अथ 16 सर्गः। वसतस्तस्य तु सुखम् राघवस्य महात्मनः शरद्व्यपाये हेमन्त ऋतुरिष्टः प्रवर्तत। स कदाचित् प्रभातायाम् शर्वर्याम् रघुनन्दनः प्रययावभिषेकार्थम् रम्याम् गोदावरीम् नदीम्। प्रह्वः कलशहस्तस्तु फीतया सह वीर्यवान् पृष्ठतोऽनुव्रजन् भ्राता सौमित्रिरिदमब्रवीत्। अयम् सकालः सम्प्राप्तः प्रियो यस्ते प्रियम् वद। अलङ्कृत इवाभाति येन संवत्सरः शुभः। नीहारपरुषो लोकः पृथिवी सस्यमालिनी। जलान्यनुपभोग्यानि सुभगो हव्यवाहनः। नवाग्रयणपूजाभिरभ्यर्च्य पितृदेवताः कृताग्रयणकाः काले सन्तो विगतकल्मषाः। प्राज्यकामा जनपदाः सम्पन्नतरगोरसाः विचरन्ति महीपाला यात्रार्थम् विजिगीषवः। सेवमाने दृढम् सूर्ये दिशमन्तकसेविता। विहीलतिलके वस्त्रीनोत्तरादिक्प्रकाशते। प्रकृत्या हिमकोशाढ्यो दूरसूर्यश्च साम्प्रतम्। यथार्थनामासु व्यक्तम् हिमवान् हिमवान् गिरिः। अत्यन्तसुखसञ्चारा मध्याह्ने स्पर्शतः सुखाः। दिवसाः सुभगादित्याश्छाया सलिलदुर्भगाः। मृदुसूर्याः सुनीहाराः पटुशीताः समारुताः। शून्यारण्या हिमध्वस्ता दिवसा भान्ति साम्प्रतम्। निवृत्ताकाशशयनाः पुष्यनीता हिमारुणाः। शीतवृद्धतरायामा स्त्रियामायान्ति साम्प्रतम्। रविसङ्क्रान्तसौभाग्यस्तुषारारुणमण्डलः। निःश्वासान्ध इवादर्शश्चन्द्रमा न प्रकाशते। ज्योत्स्ना तुषारमलिना पौर्णमास्याम् न राजते। सीतेव चातपश्यामा लक्ष्यते न च शोभते। प्रकृत्या शीतलस्पर्शो हिमविद्धश्च साम्प्रतम्। प्रवाति पश्चिमो वायुः काले द्विगुणशीतलः। बाष्पच्छन्नान्यरण्यानि यवगोधूमवन्ति च। शोभन्तेऽभ्युदिते सूर्येण दद्भिः क्रौञ्चसारसैः। खर्जूरपुष्पाकृतिभिः शिरोभिः पूर्णतण्डुलैः। शोभन्ते किञ्चिदालम्बाः शालयः कनकप्रभाः। मयूखैरुपसर्पद्भिर्हिमनीहारसंवृतैः। दूरमभ्युदितः सूर्यः शशाङ्क इव लक्ष्यते। आग्राह्य वीर्यः पूर्वाह्ने मध्याह्ने स्पर्शतः सुखः। संरक्तः किञ्चिदापाण्डुरातपः शोभते क्षितौ। अवश्याय निपातेन किञ्चित् प्रक्लिन्नशाद्वला। वनानाम् शोभते भूमिर्निविष्टतरुणातपा। स्पृशन् सुविपुलम् शीतमुदकम् विरदः सुखम्। अत्यन्ततुषितो वन्यः प्रतिसंहरते करम्। एते हि समुपासीना विहगा जलचारिणः। नावगाहन्ति सलिलमप्रगल्भा इवाहवम्। अवश्यायतमो नद्धानीहारतमसावृताः। प्रसुप्ता इव लक्ष्यन्ते विपुष्पावनराजयः। बाष्पसञ्छन्नसलिलारुतविज्ञेयसारसाः। हिमार्द्रवालुकैस्तीरैः सरितो भान्ति साम्प्रतम्। तुषारपतनाच्चैव मृदुत्वाद्भास्करस्य च। शैत्यादगाग्रस्थमपि प्रायेण रसवज्जलम्। जराजर्जरितैः पत्रैः शीर्णकेसरकर्णिकैः। नालशेषा हिमध्वस्ता न भान्ति कमलाकराः। अस्मिंस्तु पुरुषव्याघ्रकाले दुःखसमन्वितः। तपश्चरति धर्मात्मा त्वद्भक्त्या भरतः पुरे। त्यक्त्वा राज्यम् च मानम् च भोगांश्च विविधान् बहून्। तपस्वी नियताहारः शेते शीते महीतले। सोऽपि वेलामिमाम् नूनमभिषेकार्थमुद्यतः। वृतः प्रकृतिभिर्नित्यम् प्रयाति सरयूम् नदी। अत्यन्तसुखसंवृद्धः सुकुमारो हिमार्दितः। कथम् त्वपररात्रेषु सरयूमवगाहते।
पद्मपत्रे क्षणश्यामः श्रीमान् निरुदरो महान् धर्मज्ञः सत्यवादी च ह्रीनिषेवो जितेन्द्रियः प्रियाभिभाषी मधुरो दीर्घबाहुररिन्दमः सन्त्यज्य विविधान् सौख्यानार्यम् सर्वात्मनाश्रितः जितः स्वर्गस्तव भ्रात्रा भरतेन महात्मना वनस्थमपि तापस्येयस्त्वामनुविधीयते न पित्र्यमनुवर्तन्ते मातृकम् द्विपदा इति ख्यातो लोकप्रवादोऽयम् भरतेनान्यथा कृतः भर्ता दशरथो यस्याः साधुश्च भरतः सुतः कथम् नु साम्बा कैकेयी तादृशी क्रूरदर्शिनी इत्येवम् लक्ष्मणे वाक्यम् स्नेहाद्वदति धार्मिके परिवादम् जनन्यास्तमसहन् राघवो ब्रवीत् न तेऽम्बा मध्यमातात गर्हितव्या कदाचन तामेवेक्ष्वाकुनाथस्य भरतस्य कथाम् कुरु निश्चितैव हि मे बुद्धिर्वनवासे दृढव्रता भरतस्नेहसन्तप्ता बालिशी क्रियते पुनः संस्मराम्यस्य वाक्यानि प्रियाणि मधुराणि च हृद्यान्यमृतकल्पानि मनः प्रह्लादनानि च कदा ह्यहम् समेष्यामि भरतेन महात्मना शत्रुघ्नेन च वीरेण त्वया च रघुनन्दन इत्येवम् विलपंस्तत्र प्राप्य गोदावरीम् नदीम् चक्रेऽभिषेकम् काकुत्स्थः सानुजः सह सीतया तर्पयित्वाथ सलिलैस्तैः पितॄन् दैवतानपि स्तुवन्ति स्मोदितम् सूर्यम् देवताश्च तथा नघाः कृताभिषेकः सरराजरामः सीता द्वितीयः सह लक्ष्मणेन कृताभिषेकस्त्वगराजपुत्र्या रुद्रः सनन्दिर्भगवानिवेशः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 16 सर्गः।